నమస్తే అండి కే సత్యవతి భక్తి పాటి ఛానల్కి స్వాగతం ముందుగా అందరికీ ధనుర్మాస శుభాకాంక్షలు సేవాకాలం తిరువరి గళేశరణం श्रीशैलेशदयापात्रं दिभक्तादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनादसमारम्भां नादयामुनमध्यमां, अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्मा व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरो भगवतोस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानां आद्यस्य नः कुलपतेर्वकुणाविरामं श्रीमत्तदङ्ग्रियुगलं प्रणमामि मूर्ध्वा भूतं सरस्य महदाहायभट्टनाद श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्ग्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यं कर्कटे पूर्वपल्गुनां तुलसीकानानोद्भवां पाण्डे विश्वम्बरां गोदां वन्दे श्रीरङ्गनायकीं तिरुवरिगळे शरणं नमस्ते अण्डी धन्यवादं